सप्ताधिकशततमः सर्गः रामप्रतिवचनम् पुनरेवं ब्रुवाणं तं भरतं लक्ष्मणाग्रजः प्रत्युवाच ततः श्रीमान् ज्ञातिमध्येऽभि सत्कृतः उपपन्नमिदं वाक्यं यत्त्वमेवमभाषताः जातपुत्रो दशरथात् कैकेय्यां राजसत्तमात् पुरा भ्रातः पितानः सह मातरं ते समुद्वहन् मातामहे समाश्रौषीत् राज्यशुल्कमनुत्तमं दैवासुरे च सङ्ग्रामे जनन्यै तव पार्थिवः सम्प्रहृष्टो ददौ राजा वरमाराधितप्रभुः ततः सा सम्प्रतिश्राव्य तव माता यशस्विनी अयाचत नरश्रेष्ठं द्वौ वरौ वरवर्णिनी तव राज्यं नरव्याघ्र मम प्रव्राजनं तथा तौ च राजा तदा तस्यै नियुक्तप्रददौ वरौ तेन पित्राहमप्यत्र नियुक्तपुरुषर्षभ चतुर्दशवने वासं वर्षाणि वरदानिकम् सोऽहं वनमिदं प्राप्तः निर्जनं लक्ष्मणान्वितः सीतया चाप्रतिद्वन्द्वः सत्यवादे स्थितः पितुः भवानपि तथेत्येव पितरं सत्यवादिनं कर्तुमर्हति राजेन्द्र क्षिप्रमेवाभिषेचनात् ऋणान्मोचय राजानं मत्कृते भरत प्रभुं पितरं त्राहि धर्मज्ञं मातरं चाभिनन्दय श्रूयते हि पुरा तात श्रुतिर्गीता यशस्विना गयेन यजमानेन गयेष्वेव पितृन् प्रति पुन्नाम्नो नरकाध्यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः पितृन्यपाति सर्वतः एष्टव्या बहव पुत्राः गुणवन्तो बहुश्रुताः तेषां वै समवेतानाम् अपि कश्चिद् गयां व्रजेत् एवं राजर्षयः सर्वे प्रतीता राजनन्दन तस्मात्राहि नरश्रेष्ठ पितरं नरकात् प्रभो अयोध्यां गच्छ भरत प्रकृतिरनुरञ्जय शत्रुघ्न सहितो वीर सह सर्वैर्द्विजातिभिः प्रवेक्ष्ये दण्डकारण्यम् अहमप्यविलम्बयन् आभ्यां तु सहितो राजन् वैदेह्या लक्ष्मणेन च त्वं राजा भरत भव स्वयं नराणां वन्यानामहमपि राजरान् मृगाणां गच्छ त्वं पुरवरमध्य सम्प्रकृष्टः संहृष्टस्त्वहमपि दण्डकान् प्रवेक्ष्ये छायां ते दिनकरभा प्रभादमानम् वर्षत्रं भरत करोतु मूर्ध्नि शीताम् एतेषामहमपि काननद्रुमाणां छायां तामतिशयिनीं सुखी श्रयिष्ये शत्रुघ्नकुशलमतिस्तु ते सहायः सौमित्रिर्मम विदितप्रधानमित्रं चत्वारस्तनयवरा वयं नरेन्द्रं सत्यस्थं भरत च राममाविशीद इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे रामप्रतिवचनं नाम सप्ताधिकशततमः सर्गः।